मङ्गलानं च सर्वेसिं नमः वै मङ्गलं नमो अरहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवचायाणं नमो लोये सव्वसाहुणं रेसो पञ्चनमुक्तारो सर्वपापविनाशनं मङ्गलानं च सर्वेसिं मङ्गलं नमो अरहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवचायाणं नमो लोये सव्वसाहुणं रेसो पञ्चनमुक्तारो सर्वपापविनाशनं मङ्गलानं च सर्वेसिं मङ्गलं नमो अरहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवचायाणं नमो लोये सव्वसाहुणं रेसो पञ्चनमुक्तारो सर्वपापविनाशनं मङ्गलानं च सर्वेसिं मङ्गलं नमो अरहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवचायाणं नमो लोये सव्वसाहुणं रेसो पञ्चनमुक्तारो सर्वपापविनाशनं मङ्गलानं च सर्वेसिं मङ्गलं नमो अरहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवचायाणं नमो लोये सव्वसाहुणं रेसो पञ्चनमुक्तारो सर्वपापविनाशनं मङ्गलानं च सर्वेसिं